स्वस्ति प्रार्थनादिमन्त्राः। हरिः ॐ स्वस्ति न इन्द्रो वृधस्रवाः स्वस्ति नः पूषा विश्ववेदाः। स्वस्ति नस्तारक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ पायः पृथिव्यां पाय ओषधीषु पायो दिव्यन्तरिक्षे पायोधाः। पयस्वतीः प्रदिशाः सन्तु मह्यं। ॐ विष्णोरराटमसि विष्णोः स्नप्त्रेस्थो विष्णोः स्यूरसि विष्णोर्ध्रुवोऽसि। वैष्णवमसि वैष्णवे त्वा। अग्निर्देवता वातो देवता सूर्यो देवता चन्द्रमा देवता वसवो देवता रुद्रा देवता दित्या देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता। सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः। हरे भवे नाति भवे भवस्व मां भवोधाय नमः। वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः। अघोरेभ्यो खगोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानाम् ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो। ॐ शिवो नामासि स्वधितिस्ते पिता नमस्ते अस्तु मामाहि गुंसीः। निवर्तयाम्यायुखेनाध्याय प्रजननाय रायस्पोखाय सुप्रजास्त्वाय सुवीर्याय। ॐ विश्वानि देव सवितर्दुरितानि परासुव जद्भद्रान्तान्न आसुव। ॐ द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वतो शान्तिः शान्तिरेव शान्तिः सा मा शान्तिरेधि। ॐ सर्वेषां वायेख वेदानागुं रसो यस्साम सर्वेषामेवैनमेतद्वेदानागो रसेनाभिषिञ्चति। ॐ शान्तिः। शान्तिः शान्तिः सुशान्तिर्भवतु सर्वारिष्टशान्तिर्भवतु। अमृताभिषेकोऽस्तु। अस्तु अमृताभिषेकः। नमः पार्वतीपतये हर हर महादेव। अनेन पूजन पूर्वक रुद्राभिषेक कर्मणा कृतेन श्री भवानी शंकर मृत्युंजय मुक्तेश्वर महारुद्रः प्रीयतां नमः। ॐ सदाशिवार्पणमस्तु। ॐ तत्सत्।